अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मं च कर्णं च कृपं च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रारणा सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं सर्वापर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिता भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धा पितामहः सिंहनादं विनादोच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाच्च भैर्याच्च पनवानुकगोमुखः सहसैवभ्यनहन्यन्त स शब्दस्तुमुलोऽभवत् ततस्त्वेतैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवा चैव दिव्यौ शङ्खौ प्रदद्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रौ दद्मौ महाशङ्खं भीमकर्मौ वृकोदरः अनन्तविजया राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वरशासिकं द्वे च महारथः धृष्टद्युम्न विराटश्च सात्यकिश्च पराजितः द्रौपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मु पृथक् पृथक् सघोषादार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो वेणुनादयम् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पादेन अनुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्युच्युतः यावदेता निरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यन् अस्मिन् रणसमुद्यमे योऽस्य मानावेक्षेऽहं एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्त्यो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिते तत्र पश्यत्सितान् पार्थ पितॄणत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा स्वशुरान् सौहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धुनवस्थितान् कृपया प्रयाविष्टो विसीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णायुयुस्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेपदुच्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् परिदह्यते न शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे जयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगजीवितेन वा।